नमो भगवते वासुदेवाय। आज षटतिला एकादशी का पावन दिन है, जब भगवान विष्णु अपने भक्तों की परीक्षा नहीं लेते, सीधे कृपा बरसाते हैं। कहा जाता है, जो व्यक्ति आज इस मंत्र को सुन ले, उसके जीवन से दरिद्रता का द्वार बंद होने लगता है। अगर आपके जीवन में कर्ज है, तनाव है, रातों की नींद उड़ी हुई है या मेहनत के बाद भी फल नहीं मिल रहा, तो यह वीडियो आपके लिए है। यह मंत्र कोई साधारण मंत्र नहीं है। यह वह स्तुति है जिससे स्वयं देवताओं ने भगवान विष्णु को प्रसन्न किया। ध्यान रखिए, एकादशी के दिन किया गया जप 1000 दिनों के जप के बराबर फल देता है। इस वीडियो को अंत तक जरूर सुनिए, क्योंकि अंत में भगवान विष्णु कृपा को जागृत करने वाला विशेष भाव जुड़ा हुआ है। जप के दौरान मन में किसी से द्वेष न रखें, किसी को याद करके दुखी न हो। बस मन ही मन इतना कहें, हे नारायण अब संभाल लो। अगर आप चाहते हैं कि भगवान विष्णु आपकी समस्या स्वयं सुने, तो अभी कमेंट में जय श्री विष्णु लिख दीजिए। अब आंखें बंद कीजिए, मन को शांत कीजिए और पूरे विश्वास के साथ भगवान विष्णु के इस अत्यंत दुर्लभ और फलदायी मंत्र का जप प्रारंभ करते हैं। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देवदेव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते। नमो नमस्ते जगन्नाथ देव देव नमस्तुते। नमो नमस्ते पुष्कराक्ष महापुरुष पूर्वज। नमो नमस्ते पद्मनाभ शंख चक्र गदाधर। नमो नमस्ते लक्ष्मीकांत त्रैलोक्याधिपि नमोस्तुते।